श्री आदित्यस्तोत्रम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पूषार्कः शीघ्रगो रविः भगत्पृष्ट्वार्यमाहंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहनः हरिदश्वः कालवक्त्रः कर्मसाक्षी जगदपतिः पद्मिनी बोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रियो गृहपतिः सर्वलोकनमस्कृतः जपाकुसुमशङ्काशो भास्वानदितिनन्दनः ध्वान्तेप्सिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः सूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी सनश्चर्पिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवस्य देवदेवो दिवाकरः धन्वन्तरी व्याधिहर्ता दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः लोकशोकापहर्ता च कमलाकर आत्मभूः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रनलो यमश्चैव नैऋतो वरुणो नीलः ईद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विधुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः यो एतर्नामभिर्मृत्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान्धनवान् श्रीमान् जायते सनसंशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडाशान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पूषार्कः शीघ्रगो रविः भगत्पृष्ट्वार्यमाहंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहनः हरिदश्वः कालवक्त्रः कर्मसाक्षी जगदपतिः पद्मिनी बोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रियो गृहपतिः सर्वलोकनमस्कृतः जपाकुसुमशङ्काशो भास्वानदितिनन्दनः ध्वान्तेप्सिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः सूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी सनश्चर्पिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवस्य देवदेवो दिवाकरः धन्वन्तरी व्याधिहर्ता दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः लोकशोकापहर्ता च कमलाकर आत्मभूः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रनलो यमश्चैव नैऋतो वरुणो नीलः
ईद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विधुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः यो एतर्नामभिर्मृत्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् श्रीमान् जायते सनसंशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडाशान्तिर्भवेत् तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सह राजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पूषार्कः शीघ्रगो रविः भगत्पृष्ट्वार्यमाहंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहनः हरिदश्वः कालवक्त्रः कर्मसाक्षी जगदपतिः पद्मिनी बोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रियो गृहपतिः सर्वलोकनमस्कृतः जपाकुसुमशङ्काशो भास्वानदिति नन्दनः ध्वान्तेप्सिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः सूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी सनश्चर्पिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवस्य देवदेवो दिवाकरः धन्वन्तरी व्याधिहर्ता दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः लोकशोकापहर्ता च कमलाकर आत्मभूः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रनलो यमश्चैव नैऋतो वरुणो नीलः ईद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विधुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः यो एतर्नामभिर्मृत्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् श्रीमान् जायते सनसंशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडाशान्तिर्भवेत् तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सह राजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पूषार्कः शीघ्रगो रविः भगत्पृष्ट्वार्यमाहंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहनः हरिदश्वः कालवक्त्रः कर्मसाक्षी जगदपतिः पद्मिनी बोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रियो गृहपतिः सर्वलोकनमस्कृतः जपाकुसुमशङ्काशो भास्वानदिति नन्दनः ध्वान्तेप्सिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः सूरस्तपनो लोकतापनः
जगत्कर्ता जगत साक्षी सनश्चर्पिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवस्य देवदेवो दिवाकरः धन्वन्तरी व्याधिहर्ता दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः लोकशोकापहर्ता च कमलाकर आत्मभूः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रनलो यमश्चैव नैऋतो वरुणो नीलः ईद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विधुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः यो एतर्नामभिर्मृत्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान्धनवान् श्रीमान् जायते सनसंशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडाशान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पूषार्कः शीघ्रगो रविः भगत्पृष्ट्वार्यमा हंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहनः हरिदश्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनी बोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रियो गृहपतिः सर्वलोकनमस्कृतः जपाकुसुमशङ्काशो भास्वानदितिनन्दनः ध्वान्तेप्सिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः सूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी सनश्चर्पिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवस्य देवदेवो दिवाकरः धन्वन्तरी व्याधिहर्ता दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः लोकशोकापहर्ता च कमलाकर आत्मभूः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रनलो यमश्चैव नैऋतो वरुणो नीलः ईद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विधुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः यो एतर्नामभिर्मृत्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान्धनवान् श्रीमान् जायते सनसंशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडाशान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पूषार्कः शीघ्रगो रविः भगत्पृष्ट्वार्यमा हंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहनः
हरिदश्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनी बोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रियो गृहपतिः सर्वलोकनमस्कृतः जपाकुसुमशङ्काशो भास्वानदिति नन्दनः ध्वान्तेप्सिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः सूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी सनश्चर्पिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवस्य देवदेवो दिवाकरः धन्वन्तरी व्याधिहर्ता दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः लोकशोकापहर्ता च कमलाकर आत्मभूः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रनलो यमश्चैव नैऋतो वरुणो नीलः ईद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विधुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः यो एतर्नामभिर्मृत्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् श्रीमान् जायते सनसंशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडाशान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पूषार्कः शीघ्रगो रविः भगत्पृष्ट्वार्यमा हंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहनः हरिदश्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनी बोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रियो गृहपतिः सर्वलोकनमस्कृतः जपाकुसुमशङ्काशो भास्वानदिति नन्दनः ध्वान्तेप्सिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः सूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी सनश्चर्पिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवस्य देवदेवो दिवाकरः धन्वन्तरी व्याधिहर्ता दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः लोकशोकापहर्ता च कमलाकर आत्मभूः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रनलो यमश्चैव नैऋतो वरुणो नीलः ईद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विधुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः यो एतर्नामभिर्मृत्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् श्रीमान् जायते सनसंशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडाशान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम्
नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पूषार्कः शीघ्रगो रविः भगत्पृष्ट्वार्यमाहंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहनः हरिदश्वः कालवक्त्रः कर्मसाक्षी जगदपतिः पद्मिनी बोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रियो गृहपतिः सर्वलोकनमस्कृतः जपाकुसुमशङ्काशो भास्वानदिति नन्दनः ध्वान्तेप्सिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः सूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी सनश्चर्पिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवस्य देवदेवो दिवाकरः धन्वन्तरी व्याधिहर्ता दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः लोकशोकापहर्ता च कमलाकर आत्मभूः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रनलो यमश्चैव नैऋतो वरुणो नीलः ईद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विधुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतर्नामभिर्मृत्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् श्रीमान् जायते सनसंशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडाशान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पूषार्कः शीघ्रगो रविः भगत्पृष्ट्वार्यमाहंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहनः हरिदश्वः कालवक्त्रः कर्मसाक्षी जगदपतिः पद्मिनी बोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रियो गृहपतिः सर्वलोकनमस्कृतः जपाकुसुमशङ्काशो भास्वानदिति नन्दनः ध्वान्तेप्सिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः सूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी सनश्चर्पिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवस्य देवदेवो दिवाकरः धन्वन्तरी व्याधिहर्ता दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः लोकशोकापहर्ता च कमलाकर आत्मभूः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रनलो यमश्चैव नैऋतो वरुणो नीलः ईद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः
सौरिर्विधुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतर्नामभिर्मृत्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् श्रीमान् जायते सनसंशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडाशान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पूषार्कः शीघ्रगो रविः भगत्पृष्ट्वार्यमा हंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहनः हरिदश्वः कालवक्त्रः कर्मसाक्षी जगदपतिः पद्मिनी बोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रियो गृहपतिः सर्वलोकनमस्कृतः जपाकुसुमशङ्काशो भास्वानदितिनन्दनः ध्वान्तेप्सिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः सूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी सनश्चर्पिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवस्य देवदेवो दिवाकरः धन्वन्तरी व्याधिहर्ता दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः लोकशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रनलो यमश्चैव नैऋतो वरुणो नीलः ईद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विधुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतर्नामभिर्मृत्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् श्रीमान् जायते सनसंशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडाशान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पूषार्कः शीघ्रगो रविः भगत्पृष्ट्वार्यमा हंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहनः हरिदश्वः कालवक्त्रः कर्मसाक्षी जगदपतिः पद्मिनी बोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रियो गृहपतिः सर्वलोकनमस्कृतः जपाकुसुमशङ्काशो भास्वानदितिनन्दनः ध्वान्तेप्सिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः सूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी सनश्चर्पिता जयः
सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवस्य देवदेवो दिवाकरः धन्वन्तरी व्याधिहर्ता दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः लोकशोकापहर्ता च कमलाकर आत्मभूः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रनलो यमश्चैव नैऋतो वरुणो नीलः ईद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विधुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः यो एतर्नामभिर्मृत्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान्धनवान् श्रीमान् जायते सनसंशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडाशान्तिर्भवेत् तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम् इति श्री भविष्यपुराणे श्री आदित्यस्तोत्रम् श्री सूर्यार्पणमस्तु।